नमो नमः। प्रिय छात्राः, अद्य वयं परमलघुमञ्जूषा विषये पठामः। अस्य ग्रन्थस्य कर्ता आचार्यः नागोजिभट्टः वर्तते। अस्य ग्रन्थस्य नाम परमलघुमञ्जूषा वर्तते। अत्र मञ्जूषापदस्य अर्थः भवति पेटिका इति। तो पेटिकायां यथा महत्वपूर्णम् एव वस्तु वयं स्थापयामः, तथैव अत्रापि या मञ्जूषा वर्तते, ग्रन्थरूपा मञ्जूषा, तत्र नागोजिभट्टैः महत्वपूर्णसिद्धान्तानां संकलनं कृतं, स्थापनं कृतम्। अतएव अस्य ग्रन्थस्य नाम परमलघुमञ्जूषा इति वर्तते। अत्र परम्पराम् अनुसृत्य तत्र नागोजिभट्टाः मंगलाचरणं कुर्वन्ति। शिवं नत्वा हि नागेशे नानिन्द्या परमा लघुः वैयाकरण सिद्धांत मंजूषैषा विरच्यते। अत्र शिवं नत्वा हि नागेशेन अनिन्द्या परमा लघुः वैयाकरण एषा वैयाकरण सिद्धांत मंजूषा विरच्यते। नागेशेन शिवं नत्वा, अत्र शिवपदेन भगवतः शिवस्यापि तत्र लाभः भवति, तथा च तथैव नागोजिभट्टस्य पितरः शिवभट्टाः सन्ति। तस्य नागोजिभट्टस्य पितुः अपि लाभो भवति। अतः पितरं शिवं च नत्वा इति उभयविध अर्थः समायाति। अनिन्द्या परमा लघुः इति विशेषणत्रयं वर्तते। अनिन्द्या वैयाकरण एषा वैयाकरण सिद्धांत मंजूषा, अनिन्द्या एषा वैयाकरण सिद्धांत मंजूषा, लघुः एषा वैयाकरण सिद्धांत लघु मंजूषा नागेशेन विरच्यते। अनिन्द्या, अनिन्द्या अर्थात निंदा रहिता इयं तत्र मंजूषा वर्तते। अत्र किमपि निंदितं नास्ति, सर्वम् अनिंदितम्, अर्थात सर्वं श्रेयस्करम् एव अत्र वर्तते। द्वितीयं वर्तते परमा लघुः। लघुः इति तु वर्तते, परन्तु लघ्वौ अपि कदाचित् अधिकत्वं भवति। अतएव लघुः इत्यत्रापि विशेषणं वर्तते। परमा अर्थात अत्यंत लघु रूपा लघुः इयं एषा वैयाकरण सिद्धांत मंजूषा वर्तते। व्याकरणं पठन्ति विदन्ति वैयाकरणाः। वैयाकरणानां निर्णीतः अर्थः सिद्धान्तः वैयाकरण सिद्धान्तः। वैयाकरण सिद्धान्तानां मंजूषा इति वैयाकरण सिद्धांत मंजूषा एषा विरच्यते। अनेन रूपेण अस्य मंगलार्थस्य तात्पर्यमागच्छति यत् नागेशेन, आचार्येण नागेशेन शिवं नत्वा अनिन्द्या परमा लघुः
एषा वैयाकरण सिद्धांत मंजूषा विरच्यते इति। मंगलाचरणानन्तरं नागोजी भट्टाः शक्तिप्रकरणे आदौ स्फोट विषये वदन्ति। स्फोटः स्फुटति अर्थः यस्मात् स्फोटः पदं स्फुट्यते अभिव्यज्यते असौ स्फोटः अर्थः इति। अत्र स्फोटानां संख्या 8 इति वर्तन्ते। तत्र प्रथमं वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः। तत्र द्विविधः भेदः, जातिस्फोटः, व्यक्तिस्फोटः। पुनः अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः। अनेन प्रकारेण संकलनया 8 स्फोटाः वर्तन्ते। आदौ वाक्यस्फोटः वर्तते। तो वाक्यस्फोटः यः वर्तते, तत्र वाक्यस्फोटे वाक्यत्वं किं वर्तते इति कथयति। किमर्थं वाक्यस्फोटस्य आदौ एव तत्र कथनं वर्तते, प्राथम्येन कथनं वर्तते, तदा कथयति यत् तस्यैव लोके अर्थबोधकत्वात् तेनैवार्थसमाप्तेश्च। अर्थात् अस्मिन् लोके वाक्येनैव अर्थबोधो भवति। अतएव तत्र वैयाकरण भूषणसारेऽपि वदति वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः। अतः वैयाकरणानां निकाये वाक्यस्फोटः एव मुख्यः भवति, यतो हि तेनैव अर्थबोधः भवति। पदसमूहो वाक्यम् इत्यपि वर्तते। पदसमूहो वाक्यम् अर्थबोधने समर्थः। तो वाक्य समाप्त पदसमूहो वाक्यम् अर्थसमाप्तौ। तो अत्र शेषः इति पदम् अंगीकृत्य अर्थात् तात्पर्यम् आगच्छति पदसमूहो वाक्यम् अर्थसमाप्तौ समर्थः भवति। अतएव आदौ वाक्यस्फोटस्य निरूपणं वर्तते। तदनन्तरं पदस्फोटः वर्तते। यतो हि वाक्यार्थज्ञाने पदार्थज्ञानस्य कारणता भवति। अतः सम्पूर्णेन वाक्येन कदाचित् शक्तिग्रहः असम्भवः वर्तते। अतएव तत्र वाक्यानां विभागः पदरूपेण कृत्वा प्रत्येकं पदस्य ज्ञानं कृत्वा तदनन्तरम् एव वाक्यस्य ज्ञानं सम्भवो भवति। अतएव पदस्फोटस्य कल्पना वर्तते। पुनः वर्णस्फोटः। तो वर्णस्फोटः प्रक्रिया निर्वाहकः वर्तते। यतो हि पदेषु पदस्य निर्माणं प्रकृति प्रत्ययेन भवति। अतः प्रकृतौ अपि अर्थवत्ता वर्तते, प्रत्ययेऽपि अर्थवत्ता वर्तते। अतएव प्रक्रिया निर्वाहकः अयं वर्णस्फोटः वर्तते। अनेन प्रकारेण वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः वर्तते। अग्रे अत्र बोधने पदात् एकस्मात् पदात् अन्यस्य अभिष्टार्थस्य बोधः भवति। तत्र कारणं किं वर्तते? किमर्थं घटपदेन कम्बुग्रीवादिमान् मतः पदार्थस्य बोधः भवति इति जिज्ञासा जायते। तदा कथयति अत्र विषये कार्यकारण भावं वदति। तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति
तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्टम ज्ञानम हेतु। तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नम प्रति इत्युक्ते घटत्व धर्मावच्छिन्न घट विषयक शाब्द बुद्धित्वावच्छिन्नम प्रति तद्धर्मावच्छिन्न निरूपित घटत्वावच्छिन्न घट निरूपित वृत्ति विशिष्टम ज्ञानम हेतु। अर्थात यत् प्रकारक यद विशेष्यक शक्तिग्रह तत्प्रकारक तद विशेष्यकोपस्थिति यत् प्रकारक यद विशेष्यकोपस्थिति तत्प्रकारक तद विशेष्यकः शाब्दबोधः अयं कश्चन विशिष्टः सिद्धान्तः वर्तते। अतएव अत्र वदति तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्टं ज्ञानम हेतु। यत्र कुत्रापि विशिष्ट पदम आगच्छति तत्र नूनं वैशिष्ट्यं किमपि भवति, वैशिष्ट्यमपि ज्ञापनीयं भवति। अत्र वृत्ति विशिष्टं ज्ञानम हेतुः इति वर्तते। अर्थात कारणता वृत्ति विशिष्टे ज्ञाने वर्तते, तदा तत्र वैशिष्ट्यं यत् समागतं वर्तते तद वैशिष्ट्यं कीदृशं वर्तते इति विषये वदति। वैशिष्ट्यं च स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्यं स्वाश्रय पद विषयकत्वमिति। अर्थात तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्टं ज्ञानम हेतुः ज्ञानम कारणम तदा एव भवति यदा वैशिष्ट्यं स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्येन भवति स्वाश्रय पद विषयकत्वेन च भवति। अस्य वैशिष्ट्यस्य कथं समन्वयो भविष्यति तदा कथयति स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्यम। तो स्वं वृत्तिः वृत्ति विषयक उद्बुद्ध संस्कार सामानाधिकरण्यम भवेत् यतो हि वृत्ति विशिष्टम ज्ञानम हेतुः। तो वृत्ति विशिष्टम ज्ञानम हेतुः इत्युक्ते तत्र वृत्ति विषयक उद्बुद्ध संस्कार सामानाधिकरण्यम ज्ञाने भवेत्, अथवा पुनः तत्र स्वविषयक उद्बुद्ध संस्कार सामान स्वाश्रय अथवा तत्र वृत्त्याश्रय पद विषयक वृत्त्याश्रय विषयक तत्र स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण स्वाश्रय पद विषयकत्वं। तो वृत्त्याश्रय पद विषयकत्वम् अपि भवेत्। तो वृत्त्याश्रय पद विषयकत्वं भवेत् इति वैशिष्ट्यं द्विविधं वर्तते। अस्तु, अत्र प्रथमस्य तत्र इति उभय संबंधेन यत्र भवेत् तत्रैव शाब्दबोधो भवति इति नागोजी भट्टः वदति। अर्थात यथा घटत्वावच्छिन्न घटस्य बोधः अपेक्षितः वर्तते चेत् घटत्व विशिष्ट घटस्य घटत्व विशिष्ट घट विषयक उद्बुद्ध संस्कारः भवेत्। घटत्व विशिष्ट घट वृत्त्याश्रय विषयको उपस्थितिः भवेत्, स्वाश्रय पद विषयकत्वं भवेत्। अत्र यथा यदि घटपदस्य ज्ञानानन्तरं बहुकालानन्तरं सः घटपदं शृणोति चेत् घटपद श्रवणानन्तरेपि शाब्दबोधः न जायते, यतो हि तत्र वैशिष्ट्यं वर्तते स्वविषयक उद्बुद्ध संस्कार सामानाधिकरण्यं भवेत्। अस्य वैशिष्ट्यस्यैव फलं वर्तते यत् यः अगृहीत वृत्तिकः भवति
येन वृत्तिः न गृहीता तस्य शाब्दबोधः न भवति। विस्मृत वृत्तिकस्य शाब्दबोधः न भवति। पूर्वं कदाचित् शाब्दबोधः कृतः परन्तु इदानीं विस्मृतः वर्तते, तदा तस्यापि शाब्दबोधः न भवति, यतोहि स्वविषयक उद्बुद्ध संस्कारः नास्ति। तो न विस्मृत वृत्तिकस्य न तत्र विस्मृत वृत्तिकस्यापि न भवति। तत्पदम् अजानतः यः वर्तते, अर्थात् तस्य पदस्य ज्ञानम् एव नास्ति, एतादृशस्य पुरुषस्यापि तत्र शाब्दबोधो न भवति। अतएव विस्मृत वृत्तिकस्य तत्पद अजानतः अथ च अगृहीत वृत्तिकः अर्थात् अगृहीत वृत्तिकस्य विस्मृत वृत्तिकस्य तत्पद अजानतः तत्र जनस्य शाब्दबोधो न भवति, यतोहि सविषयक उद्बुद्ध संस्कार सामानाधिकरण्यं नास्ति। अग्रे पुनः कथयति स्वविषयक उद्बुद्ध स्वाश्रय पद विषयकत्वं भवेत्। द्वितीयं वैशिष्ट्यं वर्तते स्वाश्रय पद विषयकत्वं भवेत्। तदा कथयति स्वाश्रय पद विषयकत्वम्। अत्र स्वाश्रय पद विषयकत्वम् इत्यत्र किं वर्तते, यथा घटपदस्य आश्रयः आकाशः वर्तते, तदा यदि द्वितीयं वैशिष्ट्यं न भविष्यति स्वाश्रय पद विषयकत्वं, तो स्वाश्रय पद विषयकत्वं ज्ञाने भवेत्। अन्यथा पद तत्र घटपदाश्रयः यः आकाशः वर्तते, यत् आकाशं वर्तते, तस्यापि तत्र बोधः घटपदोच्चारणेन भविष्यति। अर्थात् घटपदेन उपस्थितिः कस्य भविष्यति, आकाशस्य उपस्थितिः भविष्यति, यतोहि घटपदाश्रयम् आकाशं वर्तते। तथैव घटपदस्य संबंधी यः जनकः कुलालस्य जनकः वर्तते, तस्यापि उपस्थितिः कदाचित् भविष्यति। अतएव द्वितीयं वैशिष्ट्यं दीयते यत् स्वाश्रय पद विषयकत्वं भवेत्। अतएव स्वाश्रय पद विषयकत्वम् आकाशे नास्ति। अथ च अत्र अर्थात् चैत्रादिषु अपि नास्ति, अथवा तस्य पितुः अपि नास्ति। अतएव घटपद श्रवणानन्तरं घटत्वावच्छिन्न घट विषयक उपस्थितिः एव भवति, न तु पटत्वावच्छिन्न घट विषयक उपस्थितिः इति। अतएव अग्रे कथयति न हि गुड इत्युक्ते मधुरत्वं प्रकारतया गम्यते। यतोहि तत्र गुड कथनेन गुडत्वावच्छिन्न गुड विषयक उपस्थितिः भवति, मधुरत्वावच्छिन्न गुड विषयक उपस्थितिः न भवति। यतोहि अयं नियमः वर्तते यत् प्रकारक यद् विशेष्यक वृत्तिग्रहः तत्प्रकारक तद् विशेष्यक उपस्थितिः, यत् प्रकारक यद् विशेष्यक उपस्थितिः तत्प्रकारक तद् विशेष्यकः शाब्दबोधः। अतएव घटाभावाभावः घटस्वरूपः भवति, परन्तु तस्य उपस्थितिः घटत्वेन न भवति, अपितु घटाभावाभावत्वेन भवति। अनेन प्रकारेण तत्र गुडकथनेन मधुरत्वस्य तत्र प्रकारतया भानं न भवेत्। एतदर्थं तत्र नागेशभट्टेन तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्टं ज्ञानं हेतुः इति कार्यकारणभावः तत्र कार्यकारणभावः उक्तः इत्युक्त्वा विरमामि।